ओम श्री गुरुभ्यो नमः। हरि ओम। नेत्राय नेत्राय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविंदाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, वर्धनाय नमः, दामोदराय नमः, संकर्षाय नमः, वासुदेवाय नमः, वृद्धनाय नमः, निरुद्धाय नमः, पुरुषोत्तमाय नमः, हरे श्री भगवदाग्नेय भगवत्रीतृतम सभय सर्वने द्वितीय मुहूर्ते श्री महाविष्णुराग्नेय प्रवर्तमानस्य ब्रह्मणः द्वितीयवरार्धे श्वेतवराहकल्पे वैवस्वतंत्रे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमान व्यावहारिक चान्द्रमाणेन श्री प्लवनाम संवत्सरे शुभपक्षे शुभयुतो शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं गणविशेषनिष्ठायाम् अस्यां शुभयुतो श्रीमानस्य गोत्रस्नानस्य गोपालशरणस्य हत्यावचनस्य याम्नेनान्यस्य धाम्नेनान्यस्य ब्राह्मणां गौतमगोत्रस्य हरिरामाचरणस्य लक्ष्मीसमानं सर्वब्रह्माणं गौतमस्य गोत्रस्य कृष्णमाचरणस्य सूर्यमणिनन्दस्य ऐश्वर्यानन्दस्य हेमन्तनन्दस्य श्रावणमानं ब्रह्मशोधस्य अमरजीतनन्दस्य कल्याणानन्दस्य अक्षतलक्ष्मीनन्दस्य कृतिकानन्दस्य जयकुटुम्बानां राजवस्य अशोकचरणस्य लक्ष्मीबाईनन्दस्य नवज्योतिनन्दस्य कार्तिकेयनन्दस्य भानुप्रियनं स्वातिनं जयकुटुम्बानां उपनिर्वग्रस्य अशोकयादनस्य रूपारिणस्य कौशिकनन्दस्य तोरल्यादनं जयकुटुम्बानां सुवर्णसमुद्रस्य चन्द्रमूर्तिनन्दस्य वैशरणं जयकुटुम्बानां पालकुलभद्रस्य वेंकटरमणार्जन श्रीदेवं साईमनस्वरस्य साईमनोजनस्य जयकुटुम्बानां सरसारभद्रस्य नारायणनन्दस्य नकुलस्य कृष्णसायनं जयकुटुम्बानां पालकुलभद्रस्य कृष्णारेड्डस्य कृष्णारेड्डं सुमानं साईप्रतिमूर्तिनं जयकुटुम्बानां कीर्तिनोलभद्रस्य शरच्चन्द्रयुतं सुप्रियानन्दस्य भगवानितं शोभानं जयकुटुम्बानां कुर्धनालभद्रस्य हर्षवर्धनयुद्धस्य वन्यजनस्य नरसिंहायनस्य हिमवर्धनं जयकुटुम्बानां हिमवर्धनं जयकुटुम्बानां साङ्ख्यानन्दभद्रस्य श्रीशैलनन्दस्य विजयलक्ष्मीनन्दस्य श्रीकान्तनन्दस्य अनुजानन्दस्य वर्णिकानन्दस्य श्रीनाथनन्दस्य द्रवन्तिनं सहस्रं जयकुटुम्बानां कश्यपपुत्रस्य मुखे जयसिंह सुनन्दस्य विकासं अभिषेकं जयकुटुम्बानां चरगुणालभद्रस्य महिपाल्यदस्य मण्डलस्य यशवन्तरीडंस्य कवितां जयकुटुम्बानां सौरसेनभद्रस्य मनोचरणन्दस्य सुजातानन्दस्य कृष्णानन्दस्य बालाजी वेङ्कटं जयकुटुम्बानां रामनन्दभद्रस्य वेङ्कटरमणस्य लक्ष्मणं जयकुटुम्बानां अवानुसभद्रस्य वंशीकृष्णस्य हिमतनं जयकुटुम्बानां वैद्युतिमहाश्वभद्रस्य विवेकमात्रन्दस्य कल्याणस्य विष्णुवादिकान् युवान्दोलनं जयकुटुम्बानां विपुलचक्रवर्तस्य विकासनस्य पावनस्य लक्ष्मीचन्द्रस्य वैभवनं जयकुटुम्बानां अक्षतलभद्रस्य भानुशङ्करनायकस्य अनेकनायकं रवि आनन्दं सहकुटुम्बानां
बिल्वबालगोत्रस्य मल्लेशनस्य नागवेन्द्रस्य परमेश्वरस्य साहित्यं दयाकुटुम्बानां साहित्यानस्य माधवानस्य सदाकुटुम्बानां विपुलगोत्रस्य नागवेन्द्रसंदीप्नस्य मौनिकानस्य ज्ञानतीर्थनस्य वेङ्कटरमणस्य श्यामनां सहकुटुम्बानां शनकरगोत्रस्य नगेष्टानस्य नागराणीनस्य मनेश्वरनस्य सात्विकनस्य मन्नकनस्य मनम्मानस्य सहकुटुम्बानां मनम्मानस्य सहकुटुम्बानां बैलबालगोत्रस्य बाबूरानन्दस्य शिवकुमारिनन्दस्य कृष्णकरणन्दस्य विनयकार्तिकनन्दस्य दीप्तिमाधुरनन्दस्य प्रियानन्दस्य रोहितानन्दस्य सहकुटुम्बानां बसवनेरगोत्रस्य सत्यनारायणस्य चन्द्रकलानन्दस्य नरेन्द्रकुमारनन्दस्य सुनीतानन्दस्य सहर्षनन्दस्य लक्ष्मीनन्दस्य सहकुटुम्बानां व्यालकुलगोत्रस्य मोहनरेड्डस्य वाल्मीकिस्य सहकुटुम्बानां चेरुमलगोत्रस्य वेणुगोपालरेड्डस्य उमादेवीनन्दस्य हर्षवर्धनरेड्डस्य हरिवर्धनरेड्डस्य सहकुटुम्बानां पशुपतिनगोत्रस्य शिवप्रसादनन्दस्य स्वातिनन्दस्य सौरतेजन सुब्बारानन्दस्य वेङ्कटरमणस्य सहकुटुम्बानां भारतगोत्रस्य परिणामनन्दस्य शेषोनन्दस्य वेङ्कटश्रीकानन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य नरेन्द्रगौडनन्दस्य सनिधानन्दस्य कौण्डिन्यगोत्रस्य नरेन्द्रगौडनन्दस्य निधनन्दस्य शशिधरगौडन सतीशगौडन साहित्यगौडन कृतिकानन्दस्य विनयकुमारगौडनस्य अवन्तिकानं सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौडनन्दस्य राधिकानन्दस्य सौम्यानन्दस्य विजयशैलनन्दस्य राधिकानन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य नागभूषणगौडन स्वरूपिणानन्दस्य साहित्यगौडन संगीतानन्दस्य सहकुटुम्बानां जगदाभरणगोत्रस्य वेङ्कट रमणमूर्तिनन्दस्य शरणनन्दस्य फल्गुनन्दस्य सहकुटुम्बानां रामादिगोत्र संदीपनन्दस्य श्रावणश्रेयनन्दस्य सहकुटुम्बानां भास्वरब्रह्मगोत्रस्य नागराजनन्दस्य श्रीरत्नस्य शिवकुमारनन्दस्य अखिलनन्दस्य सहकुटुम्बानां रविकुलगोत्रस्य चन्द्रमौळिनन्दस्य कपिलादेवीनन्दस्य पृथ्वीनन्दस्य दुष्पनस्य निर्वीनन्दस्य सहकुटुम्बानां नागस्य गोत्रस्य शान्तिस्वरूपपात्रनन्दस्य प्रभारिनन्दस्य यानन्दस्य शशिनन्दस्य सहकुटुम्बानां मिथुनकुलगोत्रस्य ईश्वरसत्यवृतनन्दस्य योगिनन्दस्य पुत्रनन्दस्य मिहिरनन्दस्य किशोरनन्दस्य श्रीलतानन्दस्य शिवकुमारनन्दस्य कङ्क्यान् निवेदानन्दस्य गान्धिनं नितुनन्दस्य निरीश्वरनन्दस्य सहकुटुम्बानां आत्रेयगोत्रस्य सूर्यनारायणमूर्तिनन्दस्य कर्णशरणन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य कनकराजनन्दस्य सीतानन्दस्य ऋत्विकनन्दस्य सायक्षदानन्दस्य सहकुटुम्बानां उत्पन्नगोत्रस्य शिवशङ्करेणन्दस्य ज्योतिषन्दयिष्ठनन्दस्य सहकुटुम्बानां नीलकरगोत्रस्य पवनकुमारनन्दस्य पद्मावती किन्मयनन्दस्य सैनुनन्दस्य सहकुटुम्बानां वसिष्ठमहागोत्रस्य किरणकुमारनन्दस्य प्रियाङ्कानन्दस्य इप्सितानन्दस्य जयारावणनन्दस्य सहकुटुम्बानां दक्षिणमनोहरगोत्रस्य शङ्करनन्दस्य लक्ष्मीदेवीनन्दस्य मनोहरनन्दस्य वाणिज्यनन्दस्य मिहिरानन्दस्य गौतमनन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य अच्युतानन्दस्य सुवर्णनन्दस्य मिहिरानन्दस्य एवितानन्दस्य सहकुटुम्बानां वार्तुलसगोत्रस्य साम्बशिवदीपक्नन्दस्य शैलजानन्दस्य श्राव्यानन्दस्य श्रुतिनन्दस्य प्रभादेवीनन्दस्य सहकुटुम्बानां वसिष्ठमहर्षिगोत्रस्य साईदिनेशानन्दस्य श्रावणीनन्दस्य श्रीहानन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य राममोहन रावानन्दस्य रेणुकानन्दस्य साईदीक्षानन्दस्य कीर्तिनन्दस्य सहकुटुम्बानां छन्दकलगोत्रस्य संतोष कुमारनन्दस्य ललितानन्दस्य वेङ्कटम्मानन्दस्य सहकुटुम्बानां छन्दकलगोत्र
మార్కండేయ సోదరస్య రామమోహన్ రామమిస రేణుకాంతమిస డీటీనం జహగుణమానం చింతకులపత్ర సంతోష్ కుమార్ రవిరాజ వెంకటమ్మనం జహగుణమానం గౌతమపురస్య పట్టాభిరామాచరణమిస మాధవేనం జహగుణమానం భార్గవసోదరస్య రవిచంద్రాణమిస రామానుజానం జహగుణమానం మాధ్యజవర్ధస్య ఏయమంత్రమిస లక్ష్మీ లక్ష్మీ దివ్యాం లక్ష్మీరక్షణం జహగుణమానం లక్ష్మీ రక్షణం జహగుణమానం నిలుగురడగోత్రస్య రవీంద్రనాథం సుభాషణం నిహారికారణం కార్తీకరణం రామచపారణం నాగలక్ష్మణం జహగుణమానం కష్టపడి విషయాన్ని జహగుణమానం కష్టపడి ప్రవీణ్ కుమార్ రమేశ్య ఉమానమిష రత్నమిష మానసిన జహగుణమానం సరోజిని పైనానిష భాగ్యానిష శ్రీనివాసానిష కవితన సిద్ధార్థనం సహస్రమం జహగుణమానం ముత్యమడివదస్య సరోజిని పైనానిష మోహన్ శివకుమార్ శృతినానిష అభిషేకం జహగుణమానం సోమరవదస్య ఇంద్రవాయనానిష మోహన్ శివకుమార్ శృతినానిష అభిషేకం జహగుణమానం పులిభద్రస్య రాజేంద్రనిస్య నిర్మాణం నితీశం రణేశం జహగుణమానం గురసారభద్రస్య అభిషేకం రేణుకానందస్య అజితాంత రియాన్సం జహగుణమానం భారద్వజపుత్రస్య దశుషానమిస్య ఉమానమిస్య వినాయకం జహగుణమానం భారద్వజపుత్రస్య దత్తుషానమిస్య సమానం వినాయకం జహగుణమానం మార్కండేయవద్రస్య శ్రీకాంతరామ్యస మహేశ్వరణమిస అక్షితనమిస అరుష్టం జహగుణమానం మార్కండేయవద్రస్య శ్రీకాంతరామ్యస మహేశ్వరణమిస అక్షితనమిస అరుష్టం జహగుణమానం సౌరవద్రస్య విశ్వనాథ్ ప్రతాప్ యాదనమిస ధనం శ్రీయాంచలమిస నితీక్ష యాదనం జహగుణమానం శ్రీయాంచలనమిస్య నితీక్ష యాదనమిస జహగుణమానం పశుపనేటివద్రస్య అశోక్ కుమార్ రంగిస శారదానందిస హరీష్టమిస్య విక్టోరియానందిస్య దియానందిస్య స్నిగ్ధానం జహగుణమానం పాండవవర్ధస్య బాలకృష్ణనమిస మంజురానందిస్య నిరజనం దేవజనమిస నీలక్షణం దేవాంశం జహగుణమానం వడగడశ్వత్ర సత్యవతదేవనం చ మణికుమార్ రమేశ్య శ్రీగౌరినమిస్య నిష్కరమిస్య అర్జునమిస్య పార్థసారథనమిస్య శ్రీరమన్ రమేష్ స్వాధీనమిస్య శ్రీరామన్ జహగుణమానం ధోగర్లభద్రస్య దయానంద్ యదనమిస్య వరలక్ష్మీనమిస్య వాణినమిస్య వాణి సునందనమిస్య నాగరాజ యాదవం జహగుణమానం పురమాలభద్రస్య రోజనందిస్య ఇందూనందిస్య అక్షితనం నిష్ఠానం జహగుణమానం కన్నగోళభద్రస్య సైకరణమిస్య ప్రతిభానంద షణ్ముఖనందనం జహగుణమానం భూధరభద్రస్య నరసింహానందిస్య విజయలక్ష్మణం చంద్రశేఖరం రత్నానందిస్య సహగుణమానం భూధరభద్రస్య గీతశ్రేణమిస్య అర్జునందిస్య చంద్రహాసనందిస్య పునర్నామనం సహగుణమానం భారద్వజపుత్రస్య రతన్ బాలనంద్యానందిస్య అశ్వరం హర్షితానందిస్య కార్తీకరత్నం సహగుణమానం జమలగ్నిగోత్రస్య శంకరరామనందిస్య శోభారణస్య శివకుమారనందిస్య రాధికానందిస్య కవితరస్య మహేశ్వరదేవానంద సహకుటుంబానం
कौंडिन्यगोत्रस्य जयरामवर्णस्य रंजन तरुणकुमारस्य निकितानन्दस्य हर्षवर्धनं सहकुटुम्बं चन्द्रपालगोत्रस्य हरिप्रसाद ज्योतिरं जितेन्द्र प्रसाद सुनील प्रसाद सहकुटुम्बं परशुराम गोत्रस्य जयकुमार श्रद्धादेवस्य आरुद्राणां सारीणां सहकुटुम्बं कौंडिन्यगोत्रस्य वासुगुणस्य काव्यानां प्रणयनां यशस्विनं सहकुटुम्बं मराठगोत्रस्य हनुमन्तस्य लक्ष्मणस्य पार्थनं स्वातिनां शरीरं साहित्यं सहकुटुम्बं नागरिकगोत्रस्य जगदानांस्य लावण्यानांस्य दीपक नंदस्य पवन नंदस्य चलियु सारीणं सहकुटुम्बं सनातन गोत्रस्य लोकश्रीनंदस्य रणंदस्य वेन्नदानंदस्य जयमनं सहकुटुम्बं पुल्मनोर गोत्रस्य కోటేశ్వరరావు జయకుమారం వెంకటసాయినందस्य అశ్వదానం सहकुटुम्बं गार्गेश्वरस्य संज्ञानंद रविनंद भास्करं सहकुटुम्बं कालकैगोत्रस्य सोमयानांस्य रूपादेवीनांस्य शरण्यनांस्य ऋतीशनांस्य नीलेशनं सहकुटुम्बं शिवगोत्रस्य साईगुणांस्य हेमर्धनांस्य हरिधरांस्य भक्तानं सहकुटुम्बं निरोपालगोत्रस्य सुधाकररेड्डांस्य सरोजनांस्य वंशी कृष्णधरजन सरारेण मयूखनं सहकुटुम्बं टंगुटोरी गोत्रस्य वरुण कुमारिणं सुष्कं तन्मयानं मदन मोहन रेड्डांस्य भूलक्ष्मी देवनं सहकुटुम्बं कौंडिन्यगोत्रस्य धनचक्रं गौर्णंस्य राजेश्वरनंस्य हर्षवर्धन गौर्णं सहकुटुम्बं रघु सिद्धार्थनंस्य प्रियदर्शनं शोभारणं सहकुटुम्बं मोदनालगोत्रस्य राम गोपालरेड्डांस्य श्रावणांस्य गोवर्धनरेड्डांस्य विजयलक्ष्मणं सहकुटुम्बं आकर्णगोत्रस्य वेणुगोपालनांस्य वाणीश्रीनांस्य वनित्रांस्य प्रत्युषणं सहकुटुम्बं कोणालगोत्रस्य अच्युतनांस्य भक्तानांस्य राजयश्रीनं नन्दकरं सहकुटुम्बं देवालगोत्रस्य रविशंकरांस्य लीलानांस्य उमामहेश्वरं विजयलक्ष्मणं सहकुटुम्बं चतुष्टगोत्रस्य विश्वनाथ रवीन्द्रं भारद्वाजगोत्रस्य मधुनारायणस्य निखिलानं सहकुटुम्बं गाशपतिगोत्रस्य रमादेवीनंस्य मनोवदानंस्य सूर्यरावणं सहकुटुम्बं कौंडिन्यगोत्रस्य श्रीहरिहर भास्कर पल्लमराज शर्मणस्य मीनाक्षी देवीनंस्य देहेश्वरनं सहकुटुम्बं टंगुटोलगोत्रस्य सुंदर श्रीनंस्य आशाश्रीनंस्य हंसने रेड्डं विजयरेड्डं सहकुटुम्बं हंसने रेड्डिनंस्य विजयरेड्डं सहकुटुम्बं कौंडिन्यगोत्रस्य गणचक्रं गौर्णंस्य राजेश्वरनं वासनवनं साहित्यं दीपानं लतित्रं सावित्रिणं सहकुटुम्बं मुनगोलगोत्रस्य वीरप्रवीणरेड्डंस्य चैतन्यनंस्य आर्षण निर्वाणं सहकुटुम्बं शिवभद्र सुंदरकुमार स्टेलां सूर्यकुमारस्य कार्तिकेयनं सहकुटुम्बं कार्तिकेयनं सहकुटुम्बं नागेन्द्र महर्षिपुत्रस्य रंजकुमारस्य मनीषानंस्य रेणुकानंस्य धीरनंस्य ध्रुवनंस्य गौतमकुमारस्य सहकुटुम्बं
गौतमगोत्रस्य कुमाररामस्य सौजन्यानामस्य वेङ्कटनागरितेशं जयकुटुम्बानां सूर्यगोत्रस्य राजेन्द्रं सूर्यकांतस्य शिवराम कृष्णप्रसादांस्य बालाजी प्रसादांस्य कलावतीं जयकुटुम्बानां हनुमदेवगोत्रस्य वीरवेंकट सत्यनारायण वर्मानंदस्य वाणिनंदस्य सुनीलवर्मानंदस्य लक्ष्मी सत्यानंद दयानंदस्य ऋषिनंद सहगुणमानं वसिष्ठगोत्रस्य वेंकट सौंदर्यानंदस्य शिल्पानंद दयानंदस्य अर्जुनानंदस्य सहगुणमान देवत्रगोत्रस्य जगन्मोहन रावनंदस्य पावनानंदस्य तायमानसरानंदस्य भारतीनंद सहगुणमानं राजनागोत्रस्य श्रीकल्याणं सुधारं श्रीवैष्णवं सहगुणमानं वेणुलगोत्रस्य अश्वन्देवनंदस्य पावरिनंदस्य टीनरं नीलशेट्टं जयकुटुम्बानां बीतलगोत्रस्य राकेशं जयकुटुम्बानां बीतलगोत्रस्य राकेशं सहकुटुम्बानां मोनालगोत्रस्य दुर्गाप्रसादं सुब्बलक्ष्मणं सहकुटुम्बानां यशवन्तवेङ्कटसायकुमाररामस्य श्यामकी गौरीप्रियानन्दस्य सहकुटुम्बानां सुवर्णगोत्रस्य अग्निमित्रनामस्य श्रुतिनामस्य आरुष्टामस्य ज्ञानेश्वरनामस्य रत्नमारणं सहकुटुम्बानां परिगोत्रस्य अरुणकुमारनामस्य बबीतानामस्य गुणार्जनस्य गुणवर्धनं सहकुटुम्बानां परिगोत्रस्य अनिलकुमारस्य स्वप्नदीक्षण समंचिकन चंद्रकरण सहकुटुम्बानां सर्वगोत्रस्य मोहन रेड्डन सुजितन श्री रावलिंगस्य श्री लक्ष्मणानंद राजा रेड्डन सहकुटुम्बानां गौंडलगोत्रस्य रंगीगौंडस्य मंगमनानस्य साईराम गौंडन तिरसेन सहकुटुम्बानां श्रीचट्टगोत्रस्य वेंकटगोत्रस्य कार्तिकानस्य मधुरमानस्य महालक्ष्मी चार्जुन महालक्ष्मी साईज्योतिनंदस्य श्रीनिवास रावणं सत्यवतीं जयकुटुम्बानां कापरवेंकटस्य राजेनंदस्य जयमनंदस्य कृष्णं गंगामणिनंदस्य कृष्णं गंगामणिनंदस्य श्रीकांतनंदस्य मणिनं जोचरणं जयकुटुम्बानां कापरवेंकटस्य राजेनंदस्य जयमनंदस्य कृष्णंस्य गंगामणि श्रीकांतनंदस्य मणिनं जोचरणं मणिनंदस्य जोचरणं जयकुटुम्बानां जोचरणंदस्य जयकुटुम्बानां वचिकामगोत्रस्य राधाकृष्णंस्य ममता दीपकनामस्य वैशालीनंस्य वेंकटरमण नीलानंद सहकुटुम्बानां वसुदेवगोत्रस्य श्रीकांतनामस्य अमृतं श्रेयानंदस्य मुकुन्दं अनुराधनं सहकुटुम्बानां कौंडिन्यगोत्रस्य श्रीनिवासराजनंस्य कृष्णकुमारं हृषिकेशं श्रीलक्ष्मणं सहकुटुम्बानां ऋषिकेशनंस्य श्रीलक्ष्मणस्य नवीननंस्य अभिज्ञानं सहकुटुम्बानां रेजल्लगोत्रस्य चन्द्रशेखररेड्डस्य माधुरीनन्दस्य साई कृष्णरेड्डस्य वज्रमानन्दस्य सहकुटुम्बानां भारतीगलगोत्रस्य पुल्लयनन्दस्य रेजल्लगोत्रस्य चन्द्रशेखररेड्डस्य माधुरीनन्दस्य साई कृष्णरेड्डस्य वज्रमानन्दस्य सहकुटुम्बानां भारतीगलगोत्रस्य पुल्लयनन्दस्य हेमलतनन्दस्य सायन्द्रनामस्य भार्गवीनामस्य चारुहासनामस्य सूर्यतेजनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य सूर्यतेजनस्य प्रभाकररेड्डस्य मानसरेड्डस्य नाग ईश्वररेड्डं सहकुटुम्बानां
औण्डन्यमुनिगोत्रस्य नरसिंहानन्दस्य सौमित्राणान्दस्य लक्ष्मीवचनस्य गीतानन्दस्य वेदानन्दस्य आराध्यनन्दस्य सहकुटुम्बानां पुलिगोर्लवत्रस्य भद्रवेङ्कटेश्वरनन्दस्य वेङ्कटरत्नन्दस्य रमेश्वरस्य सहकुटुम्बानन्तरागमवत्रस्य श्रीनिवासनन्दस्य गोधमानन्दस्य राहुलनन्दस्य रमेशनन्दस्य सहकुटुम्बं बलिजलवत्रस्य वेङ्कटेश्वरनन्दस्य लक्ष्मणन्दस्य वेङ्कटहरिद्रनन्दस्य विजयकुमारनन्दस्य नागलक्ष्मण संतोष कुमार राम से अनुषण सानिनम से श्रेयानम से संतोष कुमार राम से अवंतिका अनुषणम से सानिनम से श्रेयान साईकरणम से राजेश्वरन दहगुण गुणगुणपदस्य नागराजनम से कृष्ण कुमार नाम कृष्णवेणनम से तीर्थनम से अक्षतनम से भ्रमणानंद दहगुण नाम ग्रेगाद्रपत्रस्य श्रीनिवासराम धनलक्ष्मणं आदित्यनं च पार्थसारथनं सहकुटुम्बानां कौण्डिन्यपत्रस्य सुनीलं च श्रीकानं धीरजं नन्दनं सहकुटुम्बानां प्रज्ञानस्वरूपस्य विजयगोपालं च लक्ष्मीकुमारनं च शरच्चन्द्राणां च लास्यां सिद्धान्तिचन्द्राणां सहकुटुम्बानां सुतेष्णसूर्यगोत्रस्य नागभूषणं ललितानं च वीरेन्द्रनं च कुमारश्रेणां च अशोकनां च अनीशां च आद्यां च यां च सहकुटुम्बानां योगपत्रस्य कुमारबाबुनं च प्रशान्तेन यजुर्वेदकुमारं च वेङ्कटरामनां च आनन्दमानं सहकुटुम्बानां सङ्गमगोत्रस्य मधुसूदनां च पद्मावतीनां च हरिप्रसादनां च मन्दिराणि गणानां च चन्द्रप्रकाशनं च योत्स्नप्रियानं च देवेशानं सहकुटुम्बानां ज्योत्स्नप्रियानं देवेशानं सहकुटुम्बानां बैरुबालगोत्रस्य अमरेन्द्ररेड्डस्य अंकल తీసుకురండి నెక్స్ట్ మండేకి నాకు తెలిసి ఇలా లైవ్ పెట్టి గుర్తుకు అనుకుంటున్నామని చెప్పాలి पैडवालगोत्रस्य अमरेन्द्ररेड्डस्य लिंगारेड्डस्य मसुमतीनन्दस्य विजयभास्कररेड्डस्य हरिप्रियानं धन्वीरेड्डस्य मन्वीरेड्डस्य सहकुटुम्बं जयन्तवर्धनस्य किरणकुमाररामस्य माधवीनं सिंहयादित्यनं लिंगं सुभद्रानं सहकुटुम्बानां भाग्यवरस्य लिंगमस्य दावलीनं सञ्जनानं च मणिहासनं सहकुटुम्बानां चण्डेश्वरगोत्रस्य विवेकानन्दस्य लीलावतीनं च विक्रान्तं च पद्मिनीनं च मनस्विनं च हर्षिनं सहकुटुम्बानां मेणोलगोत्रस्य माधवीनं सहकुटुम्बानां तलाडिगोत्रस्य शेखरं शरणितं दीक्षानं सहकुटुम्बानां कपिलमहर्षिगोत्रस्य राजेश्वरं च पुष्पनं च अभिषेकं च श्रुतिप्रियनं सहकुटुम्बानां आत्रेयगोत्रस्य वेङ्कटगोपाल कृष्णमन्त्रं नृत्यपाणं सुन्दरं च वेङ्कटसुरेश्वरं सुवर्णं सहकुटुम्बानां वेङ्कटसूर्य अच्युतराम सुब्बारणं च लीलाहरिप्रियनं च सहकुटुम्बानां मार्गनिवोदयस्य श्रीनिवासनं च मारुतिनं च रश्मिकानं सहकुटुम्बानां रश्मिकानामधेयस्य सहकुटुम्बानां रसिकानं सहकुटुम्बानां बालकवृषोदस्य वंशीकृष्णं च ललितनं च पट्टाभिरामारणं च बालसरस्वतीनं च रविकुमारं च सहकुटुम्बानां काशीपतिवरस्य लक्ष्मीनां च आदित्यनां सहकुटुम्बं रेजरवरस्य नरसयनं च ललितनं च नरसय्यनामधेयस्य अडितनामधेयस्य
वरुण कुमार चरणं मिस्य वंदनं सहकुटुम्बानां अक्षिन्तगोत्रस्य सुब्रह्मण्यं च पल्लविनं मिस्य नव्यश्रीनं मिस्य साईचरणं सहकुटुं मीनाकुलगोत्रस्य श्रीनिवासं दिव्यं च वन्देनं सहकुटुं चण्डेश्वरगोत्रस्य अशोकनान्यस्य प्रेमलतनान्यस्य राहुलनान्यस्य राकेशनं सहकुटुम्बानां चंद्रगोत्रस्य सुब्रह्मण्यनान्यस्य पल्लविनाथ नव्यश्रीनं साईचरणं सहकुटुम्बानां वैशल्यगोत्रस्य नरसिंहं ललितनं च वरुणकुमारं तरुणं च वन्दनं सहकुटुम्बानां नकुलगोत्रस्य श्रीनिवासं दिव्यानं च वन्देनं सहकुटुम्बानां चंडेश्वरगोत्रस्य अशोकनान्यस्य प्रेमलतनं च राहुलनं च राकेशनं च श्यामलानन्दस्य निर्मलाकुमारं दिवाकरं च निधनं सहकुटुम्बानां बसवेश्वरगोत्रस्य रमेश कुमार नान्यस्य वर्णनं कार्तिकनं सहकुटुम्बानां दमोदरगोत्रस्य कृष्णेनन्दस्य निरवाणस्य वर्णनं सहकुटुम्बानां मातृगोत्रस्य आदित्यनाथ निहारिकानं सहकुटुम्बानां जयवरगोत्रस्य तद्दा श्रीधरनान्यस्य प्रसन्नलक्ष्मी सन्तोषनान्यस्य देशरटन जयपुरम चौरडवर्गस्य महेंद्र यादवनाम्यस्य उमारनाम्यस्य स्नेहानाम्यस्य साईशरणाम्यस्य मनोरंजनस्य मल्लिकार्जुनाम्यस्य पद्मनाभ जयपुरमानं कौशिकगोत्रस्य रविकुमारनाम्यस्य पवन संगीतकुमारनाम्यस्य हिमाननाम्यस्य दिगांशनं जयपुरमानं त्रिवसगोत्रस्य सूर्यकुमारनाम्यस्य उषानाम्यस्य महाजन संदीपनं जयपुरमानं जनार्दनगोत्रस्य बालगंज जनाबाबुलंस्य आनंदराम सौजन्यस्य आनंदराम्यस्य सौजन्यनाम्यस्य तनुश्रीलक्ष्मणं नवनीतश्रीलक्ष्मणं जयपुरमानं आर्यकुमारं गोत्रस्य वेङ्कटस्वामिनाम्यस्य पद्मावतीनाम्यस्य नित्यश्रीनाम्यस्य आदित्यनाम्यस्य संयमानां यङ्कप्पनं जयपुरमानं अनन्तरशोधस्य अनन्तरशोधस्य रतनाम्यस्य राजेश्वरं जयपुरमानं अक्षिन्द्रभद्रस्य वेङ्कटेकरवरदस्य वेङ्कटरेड्डन्यस्य श्रीदेवीनाम्यस्य मन्वितनं जयपुरमानं अक्षन्तरगोत्रस्य नरसिंहरावनाम्यस्य स्वप्नानाम्यस्य लक्ष्मीकान्ताम्यस्य हेमन्तनाम्यस्य लक्ष्मीनाम्यस्य साईशारदानं जयकुटुम्बानां बेचलगोत्रस्य राघवेश्वररावनाम्यस्य रमादेवीनाम्यस्य रविकृष्णनाम्यस्य जयदेवीनाम्यस्य जन्मीनागशैशनं जयकुटुम्बानां अनन्तरशोधरस्य श्रीनिवासनाम्यस्य मञ्जुलानाम्यस्य साईकृष्णानाम्यस्य अखिलानं जयकुटुम्बानां गायत्रीशोधरस्य निखिलनां चनुशनं जयकुटुम्बानां पालकुलवर्गस्य महेन्द्ररेड्डन्यस्य गीतनाम्यस्य निजकृष्णं जयकुटुम्बानां पालकुलवर्गस्य रवीनाम्यस्य राधिकानाम्यस्य गीतानाम्यस्य ऋषिकृष्णं जयकुटुम्बानां चन्द्रदेवस्य रवीनाम्यस्य राधिकानाम्यस्य अविनाशनाम्यस्य वीरस्वाम्यस्य लक्ष्मणं जयकुटुम्बानां शिवभद्रस्य शंकरराजुनाम्यस्य शिवभद्रस्य शंकरराजुनाम्यस्य जयदेवनाम्यस्य ओंकारनाथ शिवानीनं जयकुटुम्बानां पुण्यभद्रस्य वेङ्कटनारायणाम्यस्य दशरथनाम्यस्य यजराजनाम्यस्य श्रीनिवासनाम्यस्य मोहिनीनाम्यस्य जयकुटुम्बानां परिवारवर्गस्य कोटवीरवेङ्कटसत्यनारायणवर्मनाम्यस्य कोटवीरवेङ्कटसत्यनारायणाम्यस्य श्रीलक्ष्मणस्य दुर्गानाम्यस्य साईदुर्गाप्रसादनाम्यस्य वेङ्कटयजनं जयकुटुम्बानां मार्कण्डेयवर्गस्य वीरवेङ्कटसत्यनारायणवर्मन् वरप्रसादनाम्यस्य नागजगदीश्वरनाम्यस्य लावण्यनं च मणि सत्यावतीनं जयकुटुम्बानां गार्गीगोत्रस्य रामारावणाम्यस्य अमावतीनाम्यस्य सुरेशनाम्यस्य अश्रनाम्यस्य स्वातिनाम्यस्य मनस्विनाम्यस्य मनस्विनाम्यस्य मरलक्ष्मीगोत्रस्य गंगाधर
मिश्या वसंत कुमार देवी समितनं सहगुणमनं वसुनिवर्तस्य अरुण कुमार मिश्या हारिका सरोजन देवन सहगुणमनं गरीवतस्य रामायणं समावचन सुरेश मिश्या अर्चना मिश्या हरीश मिश्या स्वाति मिश्या मानसी मिश्या हिरण्यनाम श्रीनिधन दिनेशन सहगुणमनं कौंडिन्य महाराजस्य वर्तमान मिश्या नीतिमानं मिश्या ऋत्यानं ऋत्विकं सहगुणमनं काश्यपगोत्रस्य लक्ष्मीकुमारनन्दस्य सर्वेषु दुर्गललितनं सहकुटुम्बानां संगदेवतस्य बालराजस्य राजितानं शक्तिदानं रक्षितानं गायत्रीनं सहकुटुम्बानां मार्कण्डेयवर्तस्य महेश्वरनामस्य श्रीलतानामस्य रोहितनं सहकुटुम्बानां मधुप्रवर्तस्य विश्वनाथनामस्य स्वरूपानामस्य प्रणुपरमणस्य सप्तानामस्य नागचन्द्रानामस्य वेंकटरेड्डस्य वरदनस्य चिरगुणवर्धस्य वेंकटरेड्डस्य वरदनस्य विनयरेड्डस्य विकासस्य निखिलान् सहकुटुम्बानां पंकजवर्धस्य हरिणालस्य परमेश्वरनस्य वेंकट हर्षितनस्य रोहितस्य अविरणं सहकुटुम्बानां मचिनिवर्धस्य नरसिंहनस्य नवीननस्य विजयकुमारनस्य हेमन्तकुमारनं सहकुटुम्बानां अक्षत्रवर्धस्य पल्लवन सिंधुनस्य शत्रुघ्नस्य वासवनस्य प्रदिशनस्य ऋत्विजनस्य शरवणस्य हरदर्शन हरिणस्य सहकुटुम्बानां पुण्यवर्धस्य प्रतापनस्य रुक्मिणस्य शशानस्य रम्यनस्य रुद्रवेदनस्य हेतुवर्धनं जयगुण चौवर्धस्य विद्याधरणस्य माधव साईशरणं जयगुण चौवर्धस्य पार्यतनस्य वेंकटेशनस्य मन्त्रलक्ष्मीवर्धनं जयब्रह्मणं चूरणवर्धस्य रवीन्द्रयन्दनस्य सरस्वतीनस्य गजाननस्य शिवानन्दं जयब्रह्मणं दीक्षमहर्षवर्ध सत्यनारायणस्य सत्यनारायणस्य उमादेव्यांस्य वरुणकुमारस्य दिव्यांस्य आद्यानं देवानं जयब्रह्मणं कौंडिन्यं अतिवर्धस्य प्रकाशं सिद्धकरणंस्य विष्णुवर्धनंस्य धनुषं जयगुणं जयब्रह्मणं श्री भगवताग्नेय भगवते चरणारसिंहन्ते श्री भगवताग्नेय भक्तिं राजसंध्यं रुद्राभिषेकं वरिष्ये